विद्यासुरम्यं विषादं प्रकामं सरित्तारहारैर्ललामन्तिकामं हिमाद्रिर्ललाटे पदे चैव सिन्धु प्रियं भारतं तत्सदा दर्शनीयम् प्रियं भारतं तत्सदा दर्शनीयम् तथानां निधानं धरायां प्रदानम् इदं भारतं देवलोके न तुल्यम् यशो यस्य शुभ्रं विदेशेषु गीतं प्रियं भारतं तत्सदा पूजनीयम् प्रियं भारतं तत्सदा पूजनीयम् अनेके प्रदेशा अनेके च वेषाः अनेके रूपाणि भाषा अनेका परयत्र सर्वे वयं भारतीया प्रियं भारतं सदा रक्षणीयम् Perfect coordination of the body and the movements. सदा रक्षणीयम् सुधीरा जनायत्र युद्धेषु वीरा शरीरार्पणेनापि रक्षन्ति देशम् स्वधर्मानुरक्ता सुशीलाश्च नार्यः Wow, what an excellent